अथ नूतनयज्ञोपवीतधारणप्रयोगः। तत्र प्रयोगः स्नात्वा शुद्धवस्त्रं परिधाय आसने उपविश्य भस्मधारणं शिखाबन्धनं च कृत्वा आचमनं प्राणायामं च कृत्वा सङ्कल्पं कुर्यात्। अद्य पर्वोच्चारितवर्तमाने अमुकमासे अमुकपक्षे अमुकतिथौ मम अमुकवासरे एवं ग्रहगणविशेषेण विशिष्टायां शुभपुण्यतिथौ मम अमुकगोत्रोत्पन्नस्य अमुकशर्मणः श्रोतसमार्थकर्मानुष्ठानसिद्ध्यर्थम् अमुककर्माङ्गतवेन नूतनयज्ञोपवीतधारणमहं करिष्ये। अथ तत्र प्राक् यज्ञोपवीतप्रक्षालनम्। ॐ आपोष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वाहा शिवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्यक्षयाय जिन्वथ आपो जनयथा च नः। ततो यज्ञोपवीतं करसम्पुटं कृत्वा 10 वारं गायत्रीमन्त्रेण अभिमन्त्रयेत्। मनसा ध्यात्वा ॐ भूर्भुवः स्वः ततस्तन्तुग्रन्थिषु देवता आवाहनम्। ॐ प्रथमतन्तौ ओंकाराय नमः ओंकारम् आवाहयामि। ॐ द्वितीयतन्तौ अग्नये नमः अग्निम् आवाहयामि। ॐ तृतीयतन्तौ नागेभ्यो नमः नागान् आवाहयामि। ॐ चतुर्थतन्तौ सोमाय नमः सोमम् आवाहयामि। ॐ पञ्चमतन्तौ पितृभ्यो नमः पितॄन् आवाहयामि। ॐ षष्ठमतन्तौ प्रजापतये नमः प्रजापतिम् आवाहयामि। ॐ सप्तमतन्तौ अनिलाय नमः अनिलम् आवाहयामि। ॐ अष्टमतन्तौ यमाय नमः यमम् आवाहयामि। ॐ नवमतन्तौ विश्वेभ्यो देवेभ्यो नमः विश्वान् देवान् आवाहयामि। यज्ञोपवीतग्रन्थिमध्ये ब्रह्म विष्णुरुद्रेभ्यो नमः ब्रह्म विष्णुरुद्रान् आवाहयामि। आवाहितदेवताः सुप्रतिष्ठिताः वरदा भवत इति देवान् आवाहयित्वा प्रतिष्ठाप्य ततः पूजनं कुर्यात्। प्रणवाद्यावाहितयज्ञोपवीतदेवताभ्यो नमः गन्धाक्षतपुष्पाणि समर्पयामि। अथ सूर्यप्रदर्शनम्। ॐ तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतग्गो शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश्च शरदः शतात्। यज्ञोपवीतधारणम्। यज्ञोपवीतमिति मन्त्रस्य परमेष्ठे ऋषिः लिङ्गोक्ता देवता त्रिष्टुप्छन्दः यज्ञोपवीतधारणे विनियोगः। ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्र्यं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः। यज्ञोपवीतमसि यज्ञस्य तवा यज्ञोपवीतेनोपनय्यामि दक्षिणहस्ते धृत्वा प्रतियज्ञोपवीतम् आचमनं कुर्यात्। अथ जीर्णयज्ञोपवीतत्यागः। एतावद्दिनपर्यन्तं ब्रह्मत्वं धारितं मया जीर्णत्वात् त्वत्परित्यागो गच्छ सूत्र यथा सुखम् इति मन्त्रेण जीर्णयज्ञोपवीतं शिरोमार्गेण निस्सार्य शुद्धभूमौ त्यजेत्। पश्चात् यथाशक्ति गायत्रीमन्त्रजपं कुर्यात्। अनेन नूतनयज्ञोपवीतधारणार्थकृतेन यथाशक्ति गायत्री जपकर्मणा श्रीसविता देवता प्रियतान्न मम। अनेन नूतनयज्ञोपवीतधारणाख्येन कर्मणा मम श्रौतस्मार्थकर्मानुष्ठानसिद्धिद्वारा श्रीभगवान् परमेश्वर प्रियतान्न मम। तत्सद्ब्रह्मार्पणमस्तु।